आगे जय जगन्नाथ। हरि बोलो हरि हरि बोलो हरि हरि बोलो हरि बोलो हरि हरि बोलो हरि हरि बोलो। यदा दिग्बंगतं तेजो जगदभासयते चिरं यच्छन्नामश्चात्मभक्तेयो विद्यमामः रामा विश्वजभूतानि नारायणहमोजसा कृष्णामेजोषधि सर्वा सोमवत्पारसात्मकः अहं वैश्वानरो भक्त्वा प्राणिनं निहमास्तिकः प्राणपानसमायुक्तावजमन्यं जगदेवो पुरुषो लोके खिरश्चाक्षरैव च चरस्तर्वाणि भूतानि कुतस्थोऽक्षर उच्यते उत्तमः पुरुषस्तन्यात्मेन्द्रावृता पुरुषोत्तमं सर्वभीमसति मां सर्वभावेन भारत इति वह्यतमं शास्त्रमिदमुक्तो मया नघ एतदवद्यावद्यमां स्यात् कृतकृत्यश्च भारत। ओम तच्छते श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे कृष्णार्जुनसंवादे पुरुषोत्तमयोगाध्यायः। कृष्णार्पणमस्तु। हरिः